Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will be chanting Srimad Bhagavad Gita. The Bhagavad Gita encourages us to live life with purity, strength, discipline, honesty, kindness, and integrity in order to find our purpose and to live it fully. Ninth chapter Rajavidya Rajaguhya Yoga, that is Yoga of royal knowledge and royal secret. One who reads his Raja Yoga will be formed. Yanti Devavrata Devan Pitrun Yanti Pitruvrataha Bhutani Yanti Bhutejya Yanti Madhyaji Nopi Mam Yanti Devavrata Devan Pitrun Yanti Pitruvrataha Bhutani Yanti Bhutejya Yanti Madhyaji Nopi Mam Yanti Devavrata Devan Pitrun Yanti Pitruvrataha Bhutani Yanti Bhutejya Yanti Madhyajinopi Mam Patram Pushpam Phalam Toyam Yo Me Bhaktya Prayachati Tadaham Bhaktyu Pahruta Mashnami Prayatatmanaha Patram Pushpam Phalam Toyam Yo Me Bhaktya Prayachati Tadaham Bhaktyu Pahruta Mashnami Prayatatmanaha Patram Pushpam Phalam Toyam Yo Me Bhaktya Prayachati Tadaham Bhaktyu Mashnami Prayatatmanaha Yat Karoshi Yadasnasi Yajjuhoshi Tadasi Yat Tapasyasi Kaunteya Tat Kurushva Madarpanam Yat Karoshi Yadasnasi Yajjuhoshi Tadasi Yat Tapasyasi Kaunteya Tat Kurushva Madarpanam Yat Karoshi Yadasnasi Yajjuhoshi Tadasi Yat Tapasyasi Kaunteya Tat Kurushva Madarpanam Shubha Shubha Falairevam Mokshase Karma Bandhanaihi Sannyasa Yoga Yuktatma Vimukto Mamu Paishyasi Shubha Shubha Falairevam Mokshase Karma Bandhanaihi Sannyasa Yoga Yuktatma Vimukto Mamu Paishyasi Shubha Shubha Falairevam Mokshase Karma Bandhanaihi Sannyasa Yoga Yuktatma Vimukto Mamu Paishyasi Samoham Sarva Bhuteshu Na Me Dveshyosti Na Priyaha E Bhajanti Tu Mam Bhaktya Mayi Te Teshu Chapyaham Samoham Sarva Bhuteshu Na Me Dveshyosti Na Priyaha E Bhajanti Tu Mam Bhaktya Mayi Te Teshu
चाप्यहम् समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव स मन्तव्यः सम्यग्व्यवसितो हि सः अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव स मन्तव्यः सम्यग्व्यवसितो हि सः अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव स मन्तव्य सम्यग्व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शाश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति क्षिप्रं भवति धर्मात्मा शाश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति क्षिप्रं भवति धर्मात्मा शाश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्त प्रणश्यति मां हि पार्थ व्यपाश्रित्य एपि स्युः पापयोनयः स्त्रियौ वैश्यास्तथा शूद्रास्तेऽपि यान्ति परां गतिम् मां हि पार्थ व्यपाश्रित्य एपि स्युः पापयोनयः स्त्रियौ वैश्यास्तथा शूद्रास्तेऽपि यान्ति परां गतिम् मां हि पार्थ व्यपाश्रित्य एपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्रास्तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणाः पुण्या भक्ता राजर्षयस्तथा अनित्यमसुखं लोकमिमं प्राप्य भजस्व मां किं पुनर्ब्राह्मणाः पुण्या भक्ता राजर्षयस्तथा अनित्यमसुखं लोकमिमं प्राप्य भजस्व मां किं पुनर्ब्राह्मणा पुण्या भक्ता राजर्षयस्तदा अनित्यमसुखं लोकमिमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैव मात्मानं मत्परायणः मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैव मात्मानं मत्परायणः मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैव मात्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे राजविद्या
राजगुह्य योगो नाम नवमोऽध्यायः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। यदक्षर पदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते। विसर्ग बिन्दु मात्राणि पद पादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्य भावेन रक्ष रक्ष नारायण। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष नारायण। Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and subscribe to show your support.